अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् उत्तरभागे रक्षणकर्ता नगादिराजो विख्यात दक्षिणदेशे पदक्षालको महासागर प्रख्यात पश्यत गंगा यमुना तीरं परं पावनं भूलोके साने साने यद्दिव्यत्वं नैव सुराणामपि नाके एकमेव तत्स्थानं चैतद्देवानाम् अवतारस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् रजपूतानामेतत्स्थानम् खड्गे येषामभिमान धर्मरक्षणे युद्धे मरणम् ये मन्यते सम्मान अत्रैवासीत् प्रतापवीरो विश्वेऽस्मिन् यो बहुमान्य शीलरक्षणे भस्मीभूता अत्रा सङ्ख्या पद्मिन्य रजस्वभूतम् वीरपदाब्जै स्थानम् चैतद्देशस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् मङ्गोऽयं यद्धरणी हरिता मनोहारिणी सर्वत्र निजराष्ट्रार्थं सिद्धामरणे सन्ति बालका अप्यत्र रामकृष्ण गौरांग विवेकानंद प्रमुखा यत्रासन अरविंदाद्या क्रांतिकारका शांति पूजका यत्रासन जन्मभूरियम नेताजे प्रख्यातस्य सुभाषस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् यम दृश्यताम महाराष्ट्रभूः यत्र शिवाजी राजासि यस्य भवानी करवालेन मृच्छानां संहारोऽभूत् स्थाने स्थाने पर्वतभागे सामर्थ्याग्नि प्रकटोऽभूत् घोषो हर हर महादेव इति बाले बाले प्रविदोऽभूत् कृतं हि गौरव रक्षण कार्यम् शिवेन हिन्दू धर्मस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् भक्तिमानयं दक्षिणदेशो गोदा कृष्णा परिपुष्ट गगनस्पर्जित शिल्पकलान्वित गोपुरबालैर्विभूषित अत्र विद्यते सुजनस्थानम् सीतापतिपद परिभूतम् अत्र शङ्कराचार्या वन्द्या केरलभागे सम्भूता विजयनगर साम्राज्यमिहासीत् ख्यातम् हिन्दुस्थानस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् वन्दे मातरम् एकबालका दर्शयामि वस्ते जो हिन्दुस्थानस्य तेजो भारतवर्षस्य अस्य मृत्तिका शिरसा वन्द्या भूमिरियं बलिदानस्य वन्दे मातरम् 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 जय हिंद जय हिंद जय हिंद जय हिंद जय हिंद जय हिंद भारत माता की जय भारत माता की जय भारत माता की जय जय श्री गुरु महाराज जी की जय जय महामाई की जय जय स्वामी जी महाराज जी की
जय। जय जय जय।